नमस्कार, आप सभी का संस्कृत टीचर्स यूट्यूब चैनल में बहुत बहुत स्वागत है। आज हम षष्ठी कक्षा का संस्कृत दीपकम पाठ्यपुस्तक का तृतीय पाठ पढ़ने वाले हैं। एषः कः, एषा का, एतत् किम। बालक एकवचनं द्विवचनं बहुवचनं। बालकः बालकौ बालकाः, वृक्षः वृक्षौ वृक्षाः, गजः गजौ गजाः। स्त्रीलिंगम बालिका बालिके बालिकाः, वैद्या वैद्ये वैद्याः, अजा अजे अजाः। नपुंसकलिंगम एकवचनं द्विवचनं बहुवचनं। पत्रं पत्रे पत्राणि, चक्रम चक्रे चक्राणि, पुस्तकम पुस्तके पुस्तकानि। ये नपुंसकलिंग शब्द है। क्रियापदानि एकवचनं द्विवचनं बहुवचनं। पठति पठतः पठन्ति, पिबति पिबतः पिबन्ति, खादति खादतः खादन्ति, गच्छति गच्छतः गच्छन्ति, क्रीडति क्रीडतः क्रीडन्ति। सर्वनाम प्रयोगः सः शुकः, तौ शुकौ, ते शुकाः, एषः बालकः, एतौ बालकौ, एते बालकाः, सा शिक्षिका, ते शिक्षिके, ताः शिक्षिका, बालिका, एते बालिके, एताः बालिकाः। तत् फलं, ते फले, तानि फलानि, एतत् फलं, एते फले, एतानि फलानि। पुल्लिंगम एकवचनं सः कः, सः शिक्षकः, सः किं करोति, सः पाठयति, किं स भ्रमति, न सः न भ्रमति, सः तु पाठयति। पुल्लिंगम द्विवचनं तौ कौ, तौ मयूरौ, तौ किं कुरुतः, तौ नृत्यतः, किं तौ खादतः, न तौ न खादतः, तौ तु नृत्यतः। लिंगम बहुवचनं ते के, ते बालकाः, ते किं कुर्वन्ति, ते क्रीडन्ति, किं ते गायन्ति, न ते न गायन्ति, ते तु क्रीडन्ति। एषः कः, एषः शिक्षकः, शिक्षकः किं करोति, किम् एषः पठति, न एषः न पठति, एषः लिखति। पुल्लिंगम द्विवचनं एतौ कौ, तौ बालकौ, बालकौ किं कुरुतः, बालकौ पठतः, किम् एतौ न लिखतः, एतौ तु पठतः। पुल्लिंगम बहुवचनं ते के, एते बालकाः, बालकाः किं कुर्वन्ति, बालकाः पिबन्ति, किम् एते पिबन्ति, आम् एते फलरसं पिबन्ति। एषा का, एषा लता, एषा किं करोति, एषा खादति, किम् एषा पठति, न एषा न पठति, एषा तु खादति। एते के, एते बालिके, एते किं कुरुतः, एते धावतः, न एते न धावतः, एते तु भ्रमतः। एताः काः, एताः अजाः, एताः किं कुर्वन्ति, एताः चरन्ति, किम् एताः धावन्ति, न एताः धावन्ति, एताः तु चरन्ति। सा का, सा वृद्धा, सा किं करोति, सा विहरति, किं सा क्रीडति, न सा न क्रीडति, सा तु विहरति। स्त्रीलिंगम द्विवचनं ते के, ते अजे, ते किं कुरुतः, ते चरतः, किं ते पिबतः, न ते न पिबतः, ते तु चरतः। ताः काः, ताः महिलाः, ताः किं कुर्वन्ति, ताः धावन्ति, किं ताः गायन्ति, ताः न गायन्ति, ताः तु धावन्ति। कलिंगम एकवचनं तत् किं, तत् चंद्रयानं, किं तत् विमानं, न तत् विमानं न तत्तु चंद्रयानम् अस्ति। नपुंसकलिंगम द्विवचनं ते के, ते पुस्तके, किं ते पत्रे, ते पत्रे न ते तु पुस्तके स्तः। नपुंसकलिंगम बहुवचनं तानि कानि, तानि रेलयानानि, किं तानि बसयानानि, न तानि बसयानानि न तानि तु रेलयानानि सन्ति। नपुंसकलिंगम एकवचनं एतत् किम्, एतत् दूरदर्शनं, किम् एतत् सङ्गणकं, न एतत् सङ्गणकं न एतत्तु दूरदर्शनम् अस्ति।
नपुंसकलिंगम द्विवचनम एते के एते फले किम एते कंदुके न एते कंदुके न एते तु फले स्तः। नपुंसकलिंगम बहुवचनम एतानि कानि एतानि पुस्तकानि किम एतानि सोपानानि सन्ति न एतानि सोपानानि न एतानि तु पुस्तकानि सन्ति। इस पाठ से हम क्या सीखते हैं? पाठ से हमने सर्वनाम सीखे। कौन से? एतत् सर्वनाम और तत्सर्वनाम के पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग के रूप जो है वो हमने सीखे हैं। पुल्लिंगम एकवचनम, द्विवचनम, बहुवचनम। सः तौ सा एषः एतौ एते कः कौ के सा ते ताः एषा एते एताः का के काः ते तानि एतत् एते एतानि किम के कानि। से ज़्यादा वीडियो देखने के लिए चैनल को लाइक, शेयर और सब्सक्राइब कीजिए। धन्यवाद।